अभ्रमं भङ्गरहितम् अजडं विमलं सदा आनन्दतीर्थमतलं भजे तापत्रयापहम्। मुकोऽपि यत्प्रसादेन मुकुन्दशयनायते राजराजायते रिक्तो राघवेन्द्रं तमाश्रये। श्रीगुरुभ्यो नमः। हरिः ओम्। संस्कृतपरिषद आयोजितायां दशदिनात्मक भारतीय विज्ञानपरम्परा इति कार्यशालायाम् उपस्थितेभ्यः सर्वेभ्यः आदौ अहं सविनयं स्वागतं ब्रवीमि। मम वचः श्रूयते? आं महोदय। आं महोदय श्रूयते। आं महोदय। अत्र प्रदत्तः विषयः विद्यते न्यायदर्शनपरिचयः इति। केवलं न्यायदर्शनस्य परिचयम् अहं यथामति कर्तुं प्रयत्नं करिष्ये। तत्र आदौ न्यायदर्शने दर्शन इति शब्दः विद्यते। दर्शनं नाम एतावता बहुभिः प्रोक्तं। दर्शनं नाम दृष्टिः। लोके नानाविध ऋषीणां दृष्टिः यथा विद्यते इति तदेव दर्शनम् इति। तर्हि व्युत्पत्तिं यदि वयं पश्यामः तर्हि दृश्यते दुष्धातोः निष्पन्नः अयं शब्दः। दृश्यते अनेन इति दर्शनम्। अर्थात् येन अस्माकं दृश्यते अर्थात् अवबुध्यते ज्ञायते किं यथार्थतत्त्वं। यथार्थतत्त्वं येन अस्माकं ज्ञायते तत् दर्शनम् इति। एवञ्च अस्माकं दर्शनपठनेन यथार्थतत्त्वज्ञानं भवति इति तेषां तात्पर्यः। तेषां प्रयोजनं किं? तेषां सर्वेषां दर्शनानां प्रयोजनं किम् इत्युक्ते सर्वविध आत्यन्तिकदुःखनिवृत्तिरेव प्रयोजनं। सर्वेपि मानवाः सुखम् एव इच्छन्ति, दुःखं कदापि मा भूयात् इत्येव इच्छन्ति। तस्मात् आत्यन्तिकदुःखनिवृत्त्यर्थम् एतानि सर्वाणि दर्शनान्यपि आगतानि। तत्र दर्शनं तावत् वयं द्विधा विभक्तुं शक्नुमः। आस्तिकदर्शनं नास्तिकदर्शनम् इति। नाम ये श्रुतिप्रामाण्यम् अङ्गीकुर्वन्ति, यानि दर्शनानि श्रुतिप्रामाण्यम् अङ्गीकृत्य विषयं प्रतिपादयन्ति तानि दर्शनानि आस्तिकदर्शनानि इति। पुनः यानि दर्शनानि श्रुतिप्रामाण्यरक्षणार्थं पूर्वपक्षरूपेण यानि आगतानि दर्शनानि तानि नास्तिकदर्शनानि इति वयं द्विधा विभक्तुं शक्नुमः। तत्रापि आस्तिकदर्शनेषु अपि कानिचन दर्शनानि वेदप्रामाण्यम् अङ्गीकृत्य वेदस्य पौरुषेयत्वम् अङ्गीकुर्वन्ति। कानिचन दर्शनानि वेदस्य अपौरुषेयत्वम् अङ्गीकुर्वन्ति। अर्थात् ईश्वरप्रोक्तानि सर्वेपि वेदाः ईश्वरप्रोक्ताः इति केचन अपौरुषेयाः अर्थात् ईश्वरात् न प्रोक्ताः अथवा ईश्वरात् न निर्मिताः न रचिताः इति अपौरुषेयत्वम् इति केचन दार्शनिकाः वदन्ति। तत्र कथम् इति चेत् तत्र वस्तुतः वैदिकम् अवैदिकम् इति नाम्ना द्विधा विभक्तं दर्शनं। तत्र वैदिकदर्शने तर्कः तन्त्रः साङ्ख्यम् इति। तर्को नाम वैशेषिकदर्शनं न्यायदर्शनं। तन्त्रः इत्युक्ते शब्दः अर्थात् व्याकरणम्। अर्थः इत्युक्ते पूर्वमीमांसा पुनः उत्तरमीमांसा। साङ्ख्यम् इत्युक्ते साङ्ख्यदर्शनम्। एवञ्च आहत्य अस्माकं साङ्ख्य योग पूर्वमीमांसा उत्तरमीमांसा न्याय वैशेषिक एवं रूपेण षड् आस्तिकदर्शनानि। चार्वाक जैन बौद्ध इति अवैदिकदर्शनानि अर्थात् नास्तिकदर्शनानि। अत्र वैशेषिकदर्शनं पुनः न्यायदर्शनम् एते द्वे दर्शने वेदस्य प्रामाण्यम् अङ्गीकृत्य वेदस्य पौरुषेयत्वम् अङ्गीकृतः। इतराणि दर्शनानि
अर्थात् पूर्वमीमांसाशास्त्रं वा पूर्वमीमांसादर्शनम् उत्तरमीमांसादर्शनं साङ्ख्य योगदर्शनम् एतानि अवशिष्टानि दर्शनानि वेदस्य प्रामाण्यं तथा अपौरुषेयत्वमपि अङ्गीकुर्वन्ति एतानि दर्शनानि। इत्थं रूपेण दर्शनस्य विभागः दृष्टः। प्रकृते न्यायदर्शनम् इति विद्यते। दर्शनं नाम किमिति अवगतं। न्यायदर्शनस्य व्युत्पत्तिदर्शनात् पूर्वं तस्य कति पर्यायपदानि सन्ति, लोके कति नामानि सन्ति तस्य दर्शनस्य इति चेत् आन्वीक्षिकी, न्यायविद्या, प्रमाणशास्त्रं, हेतुशास्त्रं, तर्कशास्त्रं, वाको वाक्यम् इत्यादि रूपेण बहुविध नामानि विद्यन्ते। तत्र प्रथमम् आन्वीक्षिकी इति एकं पदं विद्यते। आन्वीक्षिकी इत्युक्ते किम् इति चेत् प्रत्यक्ष आगमाभ्याम् ईक्षितस्यैव अन्वीक्षणं तया प्रवर्तते इति आन्वीक्षिकी। अर्थात् तस्य अभिप्रायः प्रत्यक्ष पुनः आगमम् आश्रित्यैव तद् अविरुद्धतया यत् प्रवर्तते तत् न्यायशास्त्रम्, अर्थात् तथा एव आन्वीक्षिकी इत्युच्यते। उदाहरणार्थं एकम् अनुमानं वयं स्वीकर्तुं शक्नुमः। तदेव अनुमानम् इत्यपि कथयन्ति। पर्वतः वह्निमान् धूमात् इति। अत्र पर्वते अस्माकं धूम अग्न्योः नियतसामानाधिकरण्यं प्रत्यक्षेण दृष्टम्। एवञ्च प्रत्यक्षेण दृष्टस्य धूम अग्न्योः नियतसामानाधिकरण्यं यद् वर्तते तदनुगुणतया पर्वते वह्निः अनुमीयते। अतः प्रत्यक्षम् आश्रित्यैव प्रवर्तते इत्यस्मात् कारणात् इदम् आन्वीक्षिकी। यदि प्रत्यक्ष विरुद्धतया यदि वदति, उदाहरणार्थम् अस्माकं नवनीतं विद्यते। नवनीतं वयं सर्वे पश्यामः। नवनीतं कथं जायते? मथनात् जायते। तथापि तत् नवनीतम् अनुष्णम्, अर्थात् उष्णः न भवति। तथैव नाम मथनजातत्वात् नवनीतं यथा अनुष्णं तथैव अग्निः अपि मथनात् जायते, अरणिमथनात् जायते। तस्मात् अग्निः अपि अनुष्णः इति यः कोऽपि अनुमानं करोति चेत् तदा तत् प्रत्यक्षविरुद्धम्। अग्निः उष्णः इति प्रत्यक्षम् अस्माकमस्ति च प्रत्यक्षविरुद्धतया यदि अग्नौ अनुष्ण्यं यदि कथयति, यदि साधयितुं प्रयते तर्हि तत् प्रत्यक्षविरुद्धत्वात् तद् अप्रामाणिकं भवति। एवञ्च प्रत्यक्ष आगम आश्रित्यैव यदा वयं प्रयोगं कुर्मः तदा एव तत् प्रमाणं भवति इति आन्वीक्षिकी शब्देन ज्ञायते। अनन्तरं न्यायः इति पदं विद्यते। न्यायशास्त्रं खलु, तदेव न्यायदर्शनम् इति उक्तं। तर्हि न्यायः इति शब्दस्य कः अर्थः इति चेत् नि प्रापणे इत्यस्मात् धातोः निष्पन्नः अयं शब्दः। नि इत्युक्ते प्रापणं, प्राप्यन्ते। के प्राप्यन्ते? विवक्षिताः अर्थाः प्राप्यन्ते। किं प्राप्यन्ते? सिद्धिं प्राप्यन्ते। एवञ्च येन विवक्षिताः अर्थाः सर्वेपि सिद्धिं प्राप्नुवन्ति, येन भवन्ति सः न्यायः भवति। तर्हि विवक्षिताः अर्थाः के भवन्ति न्यायदर्शने इत्युक्ते चार्वाकादिमतनिराकरणपूर्वकं जगत्कारणतया ईश्वरसंस्थापनं, पुनः संशयादिनिरूपणेन वेदार्थनिर्णयः। एवञ्च एते विवक्षिताः अर्थाः येन अस्माकं सिद्धिं प्राप्नुवन्ति सः न्यायः भवति इति न्यायशब्दस्य अर्थः। इतोपि केचन प्रमाणैः अर्थपरीक्षणं न्यायः इति वदन्ति। अर्थात् प्रमाणैः वस्तुनः परीक्षणं। कति प्रमाणानि भवन्ति इत्युक्ते प्रत्यक्ष, अनुमान, उपमान, शब्द, एतानि 4 प्रमाणानि न्यायदर्शने। एतैः प्रमाणैः अर्थस्य वस्तुनः परीक्षणं क्रियते चेत् सः न्यायः भवति इति। तर्हि प्रत्यक्षं नाम किम्, अनुमानं नाम किम् इति प्रमाणविषयसन्दर्भे अग्रे अहं साधयिष्यामि।
पुनः केचन प्रतिज्ञादि अवयवसमूहो वा न्यायः इत्यपि कथयन्ति। प्रतिज्ञादि अवयवसमूहो वा न्यायः इति। न्यायः इत्युक्ते प्रतिज्ञा, हेतुः, उदाहरणम्, उपनयः, निगमनम्, एतेषां समूहः समुदायः एव न्यायः। तर्हि प्रतिज्ञा नाम का इत्युक्ते साध्यनिर्देशः प्रतिज्ञा इति न्यायसूत्रम्। अर्थात् यत् साधयितुं वयं प्रयत्नं कुर्मः तत् साध्यं भवति। यत्र साधयितुं वयं प्रयत्नं कुर्मः सः पक्षः भवति। एवञ्च पर्वते यदि वह्निं वयं साधयितुं प्रयत्नं कुर्मः तर्हि पर्वतः वह्निमान् इति यत् वाक्यं प्रयोगं कुर्मः तत् प्रतिज्ञावाक्यं भवति। अनन्तरं हेतुः। तर्हि पर्वतः वह्निमान् इति कथनेनैव सर्वेषां ज्ञानं न भवति। पर्वतः कुतः वह्निमान् भवति, यतोहि तत्र वह्निः न दृश्यते। तथापि पर्वतः वह्निमान् इति कथं भवान् वदति इति चेत् तत्र हेतुवाक्यं वक्तव्यं। किमिति इत्युक्ते उदाहरण साधर्म्यात् साध्य साधनं हेतुः इति। अर्थात् साध्यं यत् साधयति सः हेतुः भवति, कारणम्। एवञ्च पर्वते वह्निः अस्ति इति केन प्रमाणेन भवान् साधयितुं प्रयत्नं कुर्वन् अस्ति इत्युक्ते तत्र धूमः विद्यते। एवञ्च तत्र धूमः अस्ति इत्यस्मात् कारणात् पर्वते वह्निः अस्ति इति सः साधयितुं प्रयत्नं कुर्वन् अस्ति। एवञ्च येन वयं साधयामः साध्यं तत् साधनं भवति, स एव हेतुः इत्युच्यते। अनन्तरम् उदाहरणं। तर्हि पर्वते वह्निः अस्ति इति धूमदर्शनेन अस्माकं पर्वते वह्निः अस्ति इति ज्ञानं जातं। जायमानात् पूर्वं तत्र कथं भवान् वदन् अस्ति इति यदि सन्देहे तत्र एकम् उदाहरणं वक्तव्यं भवति। स एव दृष्टान्तः भवति। उदाहरणार्थं महानसः। महानसे अर्थात् पाकशालायां तत्र धूमः अपि विद्यते, अग्निः अपि विद्यते। पुनः यज्ञशालायां धूमः अपि विद्यते, वह्निरपि विद्यते। एवञ्च धूमाग्न्योः नियतसामानाधिकरण्यं विद्यते। तस्मात् इति उदाहरणं वक्तव्यम्। उदाहरणात् परं किं वक्तव्यम्? उपनयः। तथा च अयम् इति उपनयः। तथैव यथा पाकशालायां यज्ञशालादिषु धूमाग्न्योः नियतसामानाधिकरण्य विद्यमानत्वात् तादृशवह्नि व्याप्य यः धूमः वर्तते स च धूमः पर्वते अस्ति इति यत् ज्ञानं भवति सः उपनयवाक्यं भवति। अनन्तरं निगमनं नाम कन्क्लूजन्, उपसंहारः। एवञ्च तादृशवह्निव्याप्य धूमः पर्वते अस्ति इत्यस्मात् कारणात् पर्वतः वह्निमान् इति यत् प्रतिज्ञावाक्यम् उक्तं तद् समाप्तिम् एष्यति। एवं रूपेण प्रतिज्ञा, हेतु, उदाहरण, उपनय, निगमन एतादृश पञ्चवाक्य समुदाय सहितः यः भवति स एव न्यायः भवति। अत्रापि काचित् चर्चा विद्यते। केचन त्रीण्येव वाक्यानि सन्तु, प्रतिज्ञादि पञ्चवाक्यानाम् अपेक्षा नास्ति इति केचन एकमेव वाक्यं पर्याप्तं भवति इति। परन्तु वस्तुतः अस्माकं तु वाक्य अनपेक्षितं चेदपि केवल तस्य प्रोसेसिङ्ग्, अर्थात् ओके पर्वतः वह्निमान्, अनन्तरं धूमात्, कुतः तस्य उदाहरणं किं? महानसः। तस्मात् अत्रापि धूमः अत्रापि धूमस्य विद्यमानत्वात् पर्वतः वह्निमान् भवति इति एतादृश प्रक्रिया तु अवश्यं सर्वेषां बुद्धौ भवति इत्यस्मात् कारणात् पञ्चवाक्यानि अपेक्षितानि इति कश्चन सिद्धान्तः। अनन्तरं प्रतिज्ञा हेतु उदाहरण उपनय निगमनरूपः न्यायः इति केचन वदन्ति। इतोपि समस्तरूपो वा हेतुः न्यायः इत्यपि केचन वदन्ति। न्यायो नाम हेतुः।
कीदृशः हेतुः न्यायः भवति इत्युक्ते इतः पूर्वमेव उक्तं हेतुः नाम साध्यसाधनं। स च हेतुः कीदृशः भवेत् इत्युक्ते पञ्चरूपः। के ते इत्युक्ते पक्षधर्मता, सपक्षे सत्वं, विपक्षात् व्यावृत्तिः, अबाधित विषयत्वम्, असत्प्रतिपक्षम् इति। एतादृश पञ्चरूपः यः हेतुः विद्यते सः न्यायः इत्युच्यते। तर्हि पक्षधर्मता नाम का इत्युक्ते प्रथमं पक्षः इत्युक्ते कः? यत्र संदिग्धसाध्यवान् पक्षः, यत्र साध्यस्य सन्देहः यत्र भवति सः पक्षः भवति। एवञ्च पर्वतः वह्निमान् धूमात् इति अनुमानप्रयोगे अत्र वह्नेः सन्देहः कुत्र वर्तते? पर्वते वर्तते। तस्मात् तत्र पर्वते वह्निः अस्ति वा न वा इति सन्देहात् एव वयं तत्र वह्निः अस्ति इति वयं साधयितुं प्रयत्नं कुर्मः। तस्मात् कारणात् तत्र साध्यस्य सन्देहः पर्वते विद्यमानत्वात् पर्वतः पक्षः भवति। पक्षधर्मता इत्युक्ते तत्र तस्मिन् पर्वते हेतुः विद्यते। वह्निः व्याप्य यः धूमः अस्ति स च धूमः पर्वते अस्ति इति यत् ज्ञानं भवति, तादृश हेतुः एव पक्षधर्मता हेतुः। अनन्तरं स च हेतुः पुनः कीदृशः भवेत् इत्युक्ते सपक्षे सत्वम्। अर्थात् सपक्षो नाम निश्चितसाध्यवान् सपक्षः। वह्नेः यत्र निश्चयः सञ्जातः सः सपक्षः भवति। साध्यस्य निश्चयः यत्र जायते सः सपक्षः। अत्र वह्निः महानसे निश्चितः, तस्मात् कारणात् सपक्षः इत्युक्ते महानसः। महानसे सपक्षे साध्यनिश्चिते महानसे धूमस्य सत्वं, धूमः तत्र विद्यते। तस्मात् सपक्षसत्वम् अपि हेतौ विद्यते। पुनः विपक्षात् व्यावृत्तिः। विपक्षो नाम साध्याभावस्य निश्चयः यत्र भवति। साध्याभावो नाम उदाहरणार्थं पर्वतः वह्निमान् धूमात् इत्यत्र वन्यभावः साध्यं भवति। एवञ्च वन्यभावः अर्थात् वह्निः कुत्र नास्ति? कूपे नास्ति। एवञ्च विपक्षः इत्युक्ते कूपः भवति। कूपे धूमाभावः विद्यते। तस्मात् सपक्षधर्मता अपि अस्ति हेतौ, सपक्षे सत्वमपि अस्ति, विपक्षात् व्यावृत्तिरपि अस्ति, पुनः अबाधितविषयत्वम्। अबाधितविषयत्वम् इत्युक्ते येन केनापि प्रमाणेन सः हेतुः बाधितः न भवेत्। पुनः असत्प्रतिपक्षम् इत्युक्ते वन्यभावसाधकं हेत्वन्तरं न भवेत्, साध्याभावसाधकं हेत्वन्तरं न भवेत्। तादृश पञ्चरूपः यः हेतुः भवति स एव न्यायः इत्यपि विद्यते न्यायशब्दस्य व्युत्पत्तिः। एवञ्च एतादृश अनुमानसहितः यः न्यायः अस्ति तदेव हेतुशास्त्रं, तदेव तर्कशास्त्रं, प्रमाणशास्त्रम् इत्यपि वदन्ति। अत्र तर्कशास्त्रम् इत्यपि अस्ति खलु। तर्हि तर्क इति शब्दः न्यायदर्शने न्यायात् पृथक् उक्तः, अस्य शब्दस्य प्रयोगः पृथक् कृतः। तर्हि तर्को नाम कः इत्युक्ते अविज्ञाते तत्त्वे अर्थे कारणोपपत्तितः तत्त्वज्ञानार्थम् ऊहः तर्कः भवति। तर्कः नाम ऊहः, ऊहः नाम कल्पना कर्तव्या। कुत्र? अविज्ञाते अर्थे। अविज्ञाता इत्युक्ते विशेषेण अज्ञाते विषये, अर्थे इत्युक्ते विषये। उदाहरणार्थं दूरात् यत्किमपि वयं वस्तु पश्यामश्चेत् तत्र अस्माकं अयं स्थाणुः वा पुरुषो वा इति सन्देहः जायते। नाम विशेषेण तत्र ज्ञानं नास्ति अस्माकं। तस्मात् तत् किमस्ति इति तत्त्वज्ञानार्थं काचित् कल्पना कार्या। कथम् इत्युक्ते कारणोपपत्तितः, उपपत्तयः तत्र भवन्ति, हस्तपादादि चलनादिकम् एतादृश उपपत्तयः, कारणरूपाः उपपत्तयः। एवञ्च कारणरूप उपपत्तितः वयम् इदमित्थमिति यत् ज्ञानं प्राप्नुमः, अथवा या कल्पना क्रियते
सः ऊहः भवति, स एव तर्कः इत्युच्यते। एवञ्च अयञ्च तर्कः प्रमाणदर्शितविषये युक्तायुक्तविचारः क्रियते तर्केण। तस्मात् कारणात् प्रमाणसाधनभूतानाम् अर्थात् प्रमाणानां सर्वेषां प्रमाणानां सहकारी भवति। सहकारित्वेन इदं शास्त्रं तर्कशास्त्रम् इत्यपि उच्यन्ते। पुनः अन्नंभट्टशास्त्रस्य अन्नंभट्टेन तर्कसङ्ग्रहः इत्यपि कश्चन ग्रन्थः रचितः। तत्र तर्कशब्दस्य तर्क्यन्ते अर्थात् प्रतिपाद्यन्ते पदार्थाः यत्र प्रतिपाद्यन्ते सः तर्कः च न्यायशास्त्रे अथवा तर्कशास्त्रे पदार्थानां प्रतिपादनं विद्यते इत्यस्मात् कारणात् इदं तर्कशास्त्रम् इत्यपि उच्यते। अनन्तरम् अस्य शास्त्रस्य न्यायदर्शनस्य अध्यात्मविद्यात्वं विद्यते, लौकिकविद्यात्वं विद्यते, पुनः सुप्राचीनत्वमपि विद्यते। कथम् इत्युक्ते न्यायसूत्रम् एकं विद्यते, प्रमाणप्रमेय संशय प्रयोजन दृष्टान्त इत्यादि रूपेण। तत्र प्रमेये आत्मादि 12 पदार्थानां निरूपणं तत्र जातं। 12 तत्र आत्मविचारः अपि तत्र विद्यते। एवञ्च आत्मज्ञानेनैव अस्माकं मोक्षप्राप्तिः भवति इति विदितः विषयः। एवञ्च आत्मादि तत्त्वज्ञानप्रतिपादकत्वात् इदं शास्त्रम् अध्यात्मविद्या इत्यपि वयं वक्तुं शक्नुमः। पुनः सर्वेषां लौकिकानाम् उपयोगाय संशयप्रयोजनदृष्टान्तादीनामपि तत्र निरूपणं विद्यते। तस्मात् कारणात् लौकिकविद्यात्वमपि विद्यते अस्मिन् शास्त्रे। पुनः अङ्गानि वेदाश्चत्वारः मीमांसा न्यायविस्तरः धर्मशास्त्रं पुराणं च विद्याह्येताश्चतुर्दश आयुर्वेदो धनुर्वेदो गन्धर्वश्चेति ते त्रयः अर्थशास्त्रं चतुर्थं च विद्याह्यष्टादशैवताः इति स्मृत्युक्तप्रकारेण अस्य न्यायशास्त्रस्य सुप्राचीनत्वमपि विद्यते। इत्थं प्रकारेण अस्मिन् न्यायदर्शने अध्यात्मविद्यात्वं विद्यते, पुनः लौकिकविद्यात्वं विद्यते, पुनः सुप्राचीनत्वमपि विद्यते इति विशेषविषयः। अनन्तरं विद्युत् गता तथापि दृश्यते खलु? गौतमप्रणीते न्यायदर्शने 5 अध्यायाः सन्ति। तत्र प्रत्येकस्मिन्नपि अध्याये आह्निकद्वयम् आहत्य 10 आह्निकानि, 84 प्रकरणानि, 28 सूत्राणि अस्मिन् न्यायदर्शने दृश्यन्ते। तर्हि प्रथमे अध्याये 16 पदार्थानां लक्षणं निरूपितमस्ति। द्वितीये अध्याये संशयप्रमाणादीनां परीक्षा, पुनः शब्दस्य अनित्यत्वस्थापनं च तत्र कृतं विद्यते। तृतीयाध्यायस्य आह्निकद्वये पुनः चतुर्थाध्यायस्य प्रथमाह्निके आत्मादिप्रमेयानि तत्र परीक्षितानि। चतुर्थाध्यायस्य द्वितीये आह्निके तत्त्वज्ञानं किं, तत्फलं किं, तस्य कारणं किं, पुनः परमाणवः नित्यः वा अनित्यः वा इत्यादि चर्चा, परमाणु नित्यत्वं च, एते सर्वे अपि विषयाः तत्र प्रतिपादिताः विद्यन्ते। पञ्चमाध्यायस्य प्रथमाह्निके जातिभेदाः, द्वितीये आह्निके निग्रहस्थानभेदाः तत्र प्रदर्शिताः सन्ति। एवम् आहत्य 28 एते सर्वेपि विषयाः तत्र प्रतिपादिताः सन्ति। तर्हि अस्य शास्त्रस्य व्याख्यानग्रन्थाः कथम् इदं शास्त्रं प्रादुरभूत् इत्युक्ते प्रथमं सूत्राणि, सूत्राणाम् उपरि भाष्यं, भाष्योपरि वार्तिकं, वार्तिकोपरि टीका, टीकोपरि व्याख्या रचिता। गौतमप्रणीतानि न्यायसूत्राणि, एतानि सूत्राणि तावत् प्रायः क्रिस्तुपूर्वं 3य-4th शतकयोः मध्ये रचितमस्ति इति बहुभिः पण्डितैः अङ्गीकृतानि सन्ति एतानि सूत्राणि। पुनः गौतम
प्रणीतन्यायसूत्राणामुपरि पक्षिदस्वामी इति अपरनामकेन वात्स्यायनमुनिना न्यायभाष्यं रचितम्। न्यायभाष्यस्योपरि उद्योतकराचार्येण वार्तिकानि रचितानि। वार्तिकानामुपरि वाचस्पतिमिश्रेण टीकिता न्यायतात्पर्यटीका रचिता। तस्मादुपरि उदयनाचार्येण विरचिता व्याख्या विद्यते तात्पर्यपरिशुद्धिः इति। इत्थं रूपेण न्यायदर्शनम् आविर्भूतम्। एतस्मात् परं नव्यन्यायः इत्यपि कश्चन नूतनसिद्धान्तः अपि आविर्भूतः। तस्य प्रवर्तकः गङ्गेशोपाध्यायः। अनन्तरम् अत्र प्रथमं न्यायसूत्रं विद्यते प्रमाणप्रमेयसंशयप्रयोजनदृष्टान्तसिद्धान्त अवयवतर्कनिर्णयवादजल्पवितण्डा हेत्वाभास छलजातिनिग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति एकं सूत्रमस्ति। नाम आहत्य प्रपञ्चे अस्माकं एते षोडशपदार्थाः एव सन्ति। एतेषां षोडशपदार्थानां तत्त्वज्ञानात् अस्माकम् अवश्यं मोक्षप्राप्तिः भवति, आत्यन्तिकदुःखनिवृत्तिः भवति इति एतेषां प्रधानसिद्धान्तः। वस्तुतः प्रमाणप्रमेययोः एव संशयप्रयोजनदृष्टान्तसिद्धान्त एते एव केचन पदार्थाः प्रमाणे अन्तर्भवन्ति, केचन पदार्थाः प्रमेये अन्तर्भवन्ति। तथापि लौकिकानाम् अनुग्रहाय संशयप्रयोजनदृष्टान्त एतेषां सर्वेषामपि पृथक् तत्र दर्शितमस्ति। तर्हि प्रथमं तत्र प्रमाणम् इत्यस्ति। तर्हि प्रमाणं नाम किम् इत्युक्ते प्रमाकरणं प्रमाणम् इति। तर्हि प्रमाकरणं प्रमाणम् इति प्रमाणस्य ज्ञानात् पूर्वं तत्र प्रमा नाम का इति आदौ ज्ञातव्यं भवति। तर्हि का नाम प्रमा इति चेत् न्यायदर्शने ज्ञानं द्विविधं वर्तते, स्मृतिः अनुभवः इति। संस्कारमात्रजन्यं ज्ञानं स्मृतिः भवति, तद्भिन्नं ज्ञानम् अनुभवः इत्युच्यते। स च अनुभवः द्विविधः, यथार्थानुभवः अयथार्थानुभवः इति। तत्र यथार्थानुभवः एव प्रमा भवति, अयथार्थानुभवः अप्रमा भवति। यथार्थानुभवो नाम वयं तद्वति तत्प्रकारकः अनुभवः यथार्थः इत्युच्यते। अर्थात् वयं वस्तु यथा दृश्यते तथैव यदि ज्ञानं प्राप्नुमः तद् यथार्थः। उदाहरणार्थं रजतं दृष्ट्वा रजतत्वेन यदि रजतं ज्ञानं प्राप्नुमः, रजतत्ववति रजतत्वप्रकारकः अनुभवः यदा भवति, अर्थात् रजतं दृष्ट्वा इदं रजतम् इत्येव ज्ञानं यदा भवति स च अनुभवः प्रमा भवति। यदा समुद्रतीरे शुक्तिदर्शनं भवति, शुक्तिदर्शनेन अस्माकं चाकचक्यतादि दोषवशात् अस्माकं तत् रजतमिव भाति। एवञ्च शुक्तिं दृष्ट्वा यदा वयं रजतम् इदम् इति ज्ञानं प्राप्नुमः तदा अयथार्थानुभवः इत्युच्यते। एवञ्च अयथार्थानुभवः अप्रमा इति भवति। एवञ्च प्रमा इत्युक्ते यथार्थानुभवः। यथार्थानुभवस्य करणं नाम असाधारणकारणं। बहुविधकारणानि भवन्ति, तत्र असाधारणं कारणं यद्भवति तदेव करणम् इत्युच्यते, तदेव प्रमाणम्। एवञ्च यथार्थ अनुभव साधकानि प्रमाणानि भवन्ति इति कथनं जातं। तर्हि कति सन्ति प्रमाणानि इत्युक्ते प्रत्यक्ष, अनुमान, उपमान, शब्दाः प्रमाणानि इति न्यायसूत्रं विद्यते। च प्रत्यक्षं नाम इन्द्रियार्थसन्निकर्षोत्पन्नम् अव्यपदेशम् अव्यभिचारि व्यवसायात्मकं प्रत्यक्षम्। अनुमितिकरणम् अनुमानं, प्रसिद्धसाधर्म्यात् साध्यसाधनम् उपमानम्, आप्तोपदेशः इति वस्तु इति। तत्र प्रथमं प्रत्यक्षम् एकैकं प्रमाणं वयं ज्ञातुं प्रयत्नं कुर्मः। तत्र प्रत्यक्षं लक्षणं तावत् इत्थं कथितं न्यायसूत्रे, इन्द्रियार्थसन्निकर्षोत्पन्नम् अव्यपदेश्यम् अव्यभिचारि व्यवसायात्मकं प्रत्यक्षम् इति। वस्तुतः एतस्य सारांशं वयं
किमिति वदामश्चेत् इन्द्रिय अर्थसन्निकर्षं जन्यं ज्ञानं प्रत्यक्षम् इति पर्याप्तं भवति वस्तुतः, परन्तु अव्यपदेश्यमिति पदं तावत् निर्विकल्पकप्रत्यक्षार्थं, व्यवसायात्मकमिति सविकल्पकप्रत्यक्षार्थम्, अव्यभिचारी इति भ्रम संशयादि निरासनार्थं तत् एवं कथितमिति दलकृत्यविचारः तत्र दर्शितः। एवञ्च वस्तुतः इन्द्रिय अर्थ सन्निकर्षजन्यं यत् ज्ञानं भवति तदेव प्रत्यक्षम्। एवञ्च तच्च प्रत्यक्षं द्विविधम्, एकं सविकल्पकप्रत्यक्षम्, अन्यदेकं निर्विकल्पकप्रत्यक्षम् इति। निर्विकल्पकप्रत्यक्षं नाम दूरात् अस्माकं यदि अहम् उपनेत्रं निष्कास्य यत्किमपि वस्तु पश्यामश्चेत् तत् किमपि अस्ति इत्येव ज्ञायते, परन्तु तत् किमिति विशेषतया ज्ञानं न भवति। यत्र विशेषतया ज्ञानं विना केवलं किञ्चिदिदम् इति ज्ञानं यत्र भवति तद् निर्विकल्पकप्रत्यक्षम्। पुनः सप्रकारकं ज्ञानं सविकल्पकम् इति। नाम सविकल्पकप्रत्यक्षं नाम विशेषण प्रकारसहितेन, अर्थात् विशेषणसहितया अस्माकं यत्र ज्ञानं भवति। उदाहरणार्थम् अयं ब्राह्मणः, अयं श्यामः, अयं रामः, अयं कृष्णः, एवं इदं पुस्तकम्, एवं रूपेण यत्र विशेषणसहितया यत्र अस्माकं ज्ञानं भवति तद् सविकल्पकप्रत्यक्षमिति। प्रत्यक्षं द्विविधम् इति तत्र न्यायदर्शने कथितमस्ति। एवञ्च इन्द्रिय पुनः अर्थ वस्तु तयोः सन्निकर्षद्वारा, सन्निकर्षो नाम सम्बन्धः, कश्चन सम्बन्धः, एवञ्च सन्निकर्षद्वारा अस्माकं ज्ञानं जायते, प्रत्यक्षं ज्ञानं जायते, तदेव प्रत्यक्षम् इत्युच्यते। तर्हि स च सन्निकर्षः कतिविधः, केन सन्निकर्षेण, कीदृशेन सन्निकर्षेण कीदृशं ज्ञानं जायते इति चेत् तत्र षड्विधसन्निकर्षाः दर्शिताः सन्ति। संयोगः, संयुक्तसमवायः, संयुक्तसमवेतसमवायः, समवायः, समवेतसमवायः, विशेष्यविशेषणभावः इति षड्विधसन्निकर्षाः तत्र दर्शिताः सन्ति। तत्र संयोगो नाम चक्षुरिन्द्रियेण अस्माकं चक्षुरिन्द्रियस्य घटस्य च अथवा पुस्तकस्य वा सन्निकर्षः जायते। सः सन्निकर्षः कीदृशः सन्निकर्षः इत्युक्ते संयोगरूपः कश्चन सन्निकर्षः, सम्बन्धः। एवञ्च संयोगसम्बन्धेन अस्माकं अयं घटः इति ज्ञानं भवति। तर्हि चक्षुरिन्द्रियेण घटज्ञानं भवति, परन्तु घटरूपज्ञानं कथं भवति? घटरूपज्ञानं कथं भवति अस्माकम् इत्युक्ते संयुक्तसमवायः इति कश्चन सन्निकर्षः। अर्थात् गुणगुणि, गुणि नाम द्रव्यं कदापि गुणमाश्रित्यैव तिष्ठति। अतः रक्तवर्णः सर्वदा घटमाश्रित्यैव अथवा कोऽपि वर्णः द्रव्यमाश्रित्यैव तिष्ठति। तस्मात् कारणात् केन सम्बन्धेन वर्तते, तयोः सम्बन्धः कथं विद्यते इत्युक्ते समवायसम्बन्धः। एवञ्च संयुक्त चक्षुस्संयुक्तः घटः तत्र समवायसम्बन्धेन रूपं विद्यते। तस्मात् कारणात् संयुक्तसमवाय इति सम्बन्धेन अस्माकं घटरूपज्ञानं भवति। नीलः घटः इति ज्ञानं भवति अस्माकं संयुक्तसमवायसन्निकर्षेण। कदाचित् अस्माकं तद्गत रूपगतजातिज्ञानमपि भवति, रूपत्वज्ञानमपि भवति। कथम् इत्युक्ते संयुक्तसमवेतसमवायः, अर्थात् चक्षुस्संयुक्तः घटः भवति, तत्र समवेतम् अर्थात् समवायसम्बन्धेन विद्यते रूपं, तस्मिन् रूपे अपि रूपत्वं समवायसम्बन्धेन विद्यते। तस्मात् कारणात् संयुक्तसमवेतसमवायसम्बन्धेन अस्माकं रूपत्वज्ञानं भवति इति। अनन्तरं समवायः इति कश्चन सम्बन्धः। समवायः इति अर्थात् वयं शब्दं शृणुमः, शब्दसाक्षात्कारज्ञानम् अर्थात् शब्दज्ञानं कथं भवति इत्युक्ते आकाशे एव सर्वेपि शब्दाः उत्पन्नाः भवन्ति। स च आकाशः करणविवरवृत्तिः। तस्मात् कारणात् तेन अस्माकं शब्दज्ञानं भवति। केन सन्निकर्षेण इत्युक्ते समवायसन्निकर्षेण अस्माकं शब्दज्ञानं भवति। अनन्तरं शब्दत्वज्ञानं तावत् समवेतसमवायसम्बन्धेन, शब्दे शब्दत्वं समवायसम्बन्धेन विद्यते इत्यस्मात् कारणात्
समवेतसमवायसम्बन्धेन अस्माकं शब्दज्ञानं भवति, शब्दत्वज्ञानं भवति। एवञ्च एतावत्पर्यन्तं भावरूपपदार्थानां ज्ञानं जातम्। अधुना यथा अस्माकम् अत्र आसन्दः अस्ति इति ज्ञानं यथा भवति, अत्र आसन्दः नास्ति इति तेनैव प्रत्यक्षेणैव वयं ज्ञातुं शक्नुमः। तर्हि कथं तत्र? यतोहि तत्र वस्तु नास्ति, अविद्यमाने वस्तुनि कथं तत्र चक्षुषा सम्बन्धः तस्य वस्तुनः इति सन्देहः जायते। तस्मात् तत्र विशेषणविशेष्यभावः इति कश्चन सम्बन्धः अस्ति। तत्र घटाभाववत् आसन्दाभाववत् इदं भूतलम् इति ज्ञानं भवति। एवञ्च तत्र आसन्दाभावः विशेषणं, भूतलं विशेष्यम्। एवञ्च एतादृशविशेषणविशेष्यभावसम्बन्धेन अस्माकम् अभावज्ञानं भवति इति न्यायदर्शने सिद्धान्तः। इत्थं सन्निकर्षात् यत् जन्यं ज्ञानं भवति तदेव प्रत्यक्षं। तत् करणानि भवन्ति इन्द्रियाणि, तस्मात् इन्द्रियं प्रत्यक्षप्रमाणम् इति सिद्धम्। इति प्रत्यक्षस्य विषयः। अनन्तरं प्रत्यक्षप्रमाणानन्तरं तत्र प्रत्यक्षम् अनुसृत्य मानम्, अनुमानम् इत्युक्ते अनुसृत्य मानं, यत्किमपि प्रत्यक्षं वा आगमं वा आश्रित्यैव इदं प्रमाणं भवति इत्यस्मात् कारणात् अस्य अनुमानम् इत्युक्तं। अनुमानप्रमाणं। कथम् अनुमानप्रमाणम्? अनुमानं नाम किम् इत्युक्ते अनुमितिकरणम् अनुमानं भवति। नाम अनुमितेः यत् करणं भवति तदनुमानं भवति। तर्हि का नाम अनुमितिः? परामर्शजन्यं ज्ञानम् अनुमितिः भवति। तर्हि परामर्शो नाम कः? व्याप्तिविशिष्टपक्षधर्मताज्ञानं परामर्शः। तर्हि व्याप्तिः नाम का? पक्षधर्मताज्ञानम् इत्युक्ते किं? पक्षधर्मता नाम का इति चेत् तत्र उच्यते व्याप्तिः नाम नियतसाहचर्यनियमः एव व्याप्तिः। अर्थात् ययोः द्रव्ययोः अथवा ययोः वस्तु द्वयोः नियमेन सामानाधिकरण्यं यत्र दृश्यते सः व्याप्तिः इत्युच्यते। उदाहरणार्थं धूम अग्न्योः नियमेन अवश्यं यत्र अस्माकं धूमः दृश्यते तत्र निश्चयेन अग्निः भवत्येव इति धूम अग्न्योः नियमेन सामानाधिकरण्यम्, अर्थात् तदधिकरण एकत्रैव वृत्तित्वं, तदधिकरणवृत्तित्वं सामानाधिकरण्यं नाम विद्यते इत्यस्मात् कारणात् इयं व्याप्तिः। अनन्तरं पक्षधर्मता इत्युक्ते तादृश व्याप्तिविशिष्टः यः हेतुः अस्ति सः हेतुः धूमे अस्ति वा न वा। धूमे यदि अस्ति तदा पक्षधर्मता ज्ञानं भवति, यदि न भवति तर्हि पक्षधर्मता ज्ञानं न भवति। एवञ्च व्याप्तिविशिष्ट यः हेतुः अस्ति सः हेतुः पक्षे अस्ति। एवञ्च वह्निसहितः यः धूमः सः धूमः पर्वते अस्ति इति यत् वर्तते तदेव ज्ञानं पक्षधर्मता ज्ञानम् इत्युच्यते। एवञ्च का नाम व्याप्तिः इति व्याप्तिर्नाम कः इति जानीमः। पक्षधर्मता इत्युक्ते किमित्यपि वयं जानीमः। अधुना व्याप्तिविशिष्ट पक्षधर्मता ज्ञानम् अर्थात् वह्निव्याप्य यः धूमः अस्ति स च धूमः पर्वते अस्ति इति यत् ज्ञानं भवति तत् ज्ञानम् एव परामर्शः इत्युच्यते। अनन्तरं तादृशपरामर्शजन्यम् अर्थात् वह्निव्याप्य धूम वानयं पर्वतः इति ज्ञानजन्यं यत् ज्ञानं भवति सा अनुमितिः इत्युच्यते। तेन वह्निव्याप्य धूमः अस्मिन् पर्वते अस्ति इति ज्ञानेन अस्माकं किं ज्ञानं जायते तदनन्तरम् इत्युक्ते पर्वतः वह्निमान् इति ज्ञानं जायते, सा एव अनुमितिः इत्युच्यते। एवञ्च एतादृश अनुमितेः करणं किं भवति तदेव अनुमानं, तदेव हेतुः इत्युच्यते। एवञ्च तच्च अनुमानं वस्तुतः द्विविधम् इति कथयन्ति, स्वार्थानुमानं परार्थानुमानमिति। तत्र स्वार्थानुमानम् इत्युक्ते स्व अनुमितेः हेतुः, स्व अनुमितेः कारणं यत् भवति तद् स्वार्थानुमानम्। उदाहरणत्वेन एकोऽपि पाकशालादिषु यज्ञशालादिषु धूम अग्न्योः नियतसामानाधिकरण्यं दृष्ट्वा यदा अन्यत्र कुत्रापि गच्छति चेत् तत्र केवलं स्थले
केवलं धूमदर्शनं भवति। केवलं धूमदर्शनेन सः व्याप्तिं स्मरति च व्याप्तिं स्मृत्वा ओ यत्र धूमः तत्र अग्निः भवति इति व्याप्तिं स्मृत्वा तया व्याप्त्या परामर्शजन् तया व्याप्तः सः किं चिन्तयति ओ वह्निः वह्निः व्याप्यः यः धूमः भवति स च धूमः अत्र अस्ति इत्यस्मात् कारणात् अत्र अस्मिन् प्रदेशे वह्निः अस्ति। एतादृशचिन्तना या भवति तदेव स्वार्थानुमानम् इत्युच्यते। यत् ज्ञातवान् तद् अन्यं प्रति यदि सः बोधयितुं प्रयत्नं करोति तदा वाक्यानि अपेक्षितानि। कति वाक्यानि अपेक्षितानि अन्यं प्रति बोधयितुम् एतम् अमुं विषयं चेत् तत्र पञ्च अवयववाक्यानि। इतः पूर्वमेव उक्तं प्रतिज्ञा पर्वतः प्रथमं किं वक्तव्यं पर्वतः वह्निमान् इति वदति। कुतः तत्र कारणं किम् इत्युक्ते तत्र धूमः अस्ति। धूमः अस्ति चेत् तत्र वह्निः भवति वा इति प्रश्ने आं भवति। उदाहरणार्थं यज्ञशाला तत्र धूमः अस्ति वह्निरपि अस्ति। अनन्तरम् उपनयः एवञ्च अत्रापि तादृश वह्निव्याप्यः यः धूमः वह्निसहितः यः धूमः अत्र अस्ति। तस्मात् कारणात् निगमनं तस्मात् कारणात् तादृशधूमसत्त्वात् अस्मिन् प्रदेशे पर्वतः वह्निमान् भवति इति यत् कथनमस्ति तदेव परार्थानुमानं। पञ्चवाक्यसहित अनुमानं यदा प्रयोगं करोति अन्यं प्रति बोधयितुं तद् परार्थानुमानम् इत्युच्यते। अत्र प्रतिज्ञा अत्र काचित् चर्चापि विद्यते। केवलं पर्वतः वह्निमान् इति कथनेनैव केषाञ्चन जनानां ओ अस्तु पर्वतः वह्निमान् इति सः सर्वं स्मृत्वा सः साक्षात् अवगन्तुं शक्नोति इत्यपि तत्र वादान्तरं विद्यते। न्यायसूत्रे तावत् तत्पूर्वकं त्रिविधम् अनुमानं पूर्ववत् शेषवत् सामान्यतो दृष्टञ्च इति सूत्रं विद्यते। अर्थात् अनुमानं त्रिविधमत्र पूर्ववत् शेषवत् सामान्यतो दृष्टञ्च इति। अत्र पूर्ववत् अनुमानम् इत्युक्ते यत्र कारणेन कार्यम् अनुमीयते तत् पूर्ववत् अनुमानम्। अर्थात् कारणं दृष्ट्वा तत्र कार्यस्य अनुमितिः। उदाहरणार्थं अधुना वृष्टिकालात् गगनं पश्यामः आकाशं पश्यामः। आकाशे अस्माकं मेघावृतः भवति आकाशः। एवञ्च मेघावृतः अस्ति इत्यस्मात् कारणात् अत्र वृष्टिः भविष्यति कार्यस्य कार्यानुमानं करोति। वृष्टिः भविष्यति इति ज्ञात्वा सः अस्मात् झटिति पलायनं करोति। ओ वृष्टिः आगच्छति इत्यस्मात् कारणात्। एवञ्च कारणेन यत्र कार्यस्य अनुमानं करोति तत् पूर्ववत् अनुमानम् इति। पुनः शेषवत् अनुमानम् इत्युक्ते कार्यं दृष्ट्वा कारणस्य अनुमानं यत्र क्रियते तत् शेषवत् अनुमानम् इति। उदाहरणार्थं वयं प्रातः उत्थाय यदा मार्गं पश्यामः तदा सर्वं जलभूयिष्ठमस्ति। तेन किं चिन्तयामः रात्रौ अत्र वृष्टिः सञ्जाता इति। एवञ्च कार्यं दृष्ट्वा वयं कारणम् ऊहां कर्तुं शक्नुमः अनुमातुं शक्नुमः। एतत् शेषवत् अनुमानम् इति। पुनः सामान्यतो दृष्टानुमानं नाम वस्तुतः कार्यकारणभावसम्बन्धः द्वयोः कार्यकारणभावसम्बन्धं विनापि नियतसामानाधिकरण्यज्ञानेन वयं यत्र अनुमातुं शक्नुमः तत् सामान्यतो दृष्टमिति कथयन्ति। उदाहरणार्थम् अत्र प्रातःकाले सूर्यः पूर्वस्यां दिशि उदयति सायाह्ने पश्चिमां दिशि अवतरति। एवञ्च भानौ सूर्ये गतिः अस्ति इति वयम् अनुमातुं शक्नुमः। कथम् इत्युक्ते सः गमनं प्रातः अत्र आसीत् सायाह्ने तत्र गतवान्। एवञ्च गमनं विना एकस्मात् स्थानात् अपरत्र गमनस्य अशक्यम्। अशक्यत्वात् किम् अनुमातुं शक्नुमः सूर्ये गतिः अस्ति इति वयम् अनुमातुं शक्नुमः। एवमेव पर्वतः वह्निमान् धूमात् इत्यादिषु स्थलेषु बहुस्थलेषु वयम् एतादृशनियतसामानाधिकरण्येन वयम् अनुमातुं शक्नुमः। एवञ्च एतावत्पर्यन्तं वयं यः सद् हेतुः भवति तत् साधयितुं शक्नोति साध्यम् इति वयं दृष्टवन्तः। तर्हि यः हेतुः साध्यं साधयितुं न शक्नोति इत्यपि वयं यदि जानीमः
तदा सर्वत्र लोके इतरशास्त्र पठने तत् सुलभं भवति। तर्हि तदर्थमेव तत्र न्यायशास्त्रे हेत्वाभासाः तत्र दर्शिताः। हेत्वाभासाः इत्युक्ते हेतुवत् आभासन्ते इति हेत्वाभासाः। वस्तुतः हेतवः न सन्ति, परन्तु हेतुरिव तत् भासते, अतः दुष्टहेतवः इति वदन्ति। अथवा हेतोः आभासः हेत्वाभासः इति। तत् हेतौ दोषाः यदि भवन्ति तदा तेन हेतुना अस्माकं साध्यज्ञानं भवति। केचन अनुमितिं ज्ञानं न जनयन्ति, केचन व्याप्तिज्ञानमेव न जनयन्ति। इत्थं प्रकारेण सव्यभिचार विरुद्ध सत्प्रतिपक्ष असिद्ध बाधित एते दुष्टहेतवः अथवा सव्यभिचार विरुद्ध सत्प्रतिपक्ष असिद्ध बाध एवं रूपेण दुष्ट हेतौ दोषाः एते पञ्चदोषाः भवन्ति। कथं भवन्ति इत्युक्ते प्रथमं पश्यामः सव्यभिचारः इति। सव्यभिचारः त्रिविधः भवति: साधारणः, असाधारणः, अनुपसंहारी इति। साधारणसव्यभिचारं नाम साध्याभाववत् वृत्तिः हेतुः साधारणः व्यभिचारः। अत्र एकम् अनुमानप्रयोगं पश्यामः। पर्वतः वह्निमान् प्रमेयत्वात् इति यदि वदामि, अत्र पर्वतः पक्षः, वह्निः साध्यं, प्रमेयत्वं हेतुः भवति। एवञ्च अत्र साध्यं वह्निः, साध्याभावः वन्यभावः। वन्यभावः कुत्र अस्ति? ह्रदे अस्ति। परन्तु ह्रदे प्रमेयत्वं विद्यते, नाम प्रमाविषयत्वं। प्रमेयत्वं नाम प्रमाविषयत्वं। कूपः प्रमाविषयः एव, प्रमा एव भवति। प्रमाविषयत्वं कूपे अस्ति। तस्मात् कारणात् साध्याभाववत् कूपे, साध्याभाववति कूपे हेतुसत्वं, प्रमेयत्वस्य विद्यमानत्वात् अयं साधारणव्यभिचारः। पुनः असाधारणव्यभिचारो नाम सर्वसपक्षविपक्षव्यावृत्तः पक्षमात्रवृत्तिः असाधारणः इति। नाम यस्य हेतोः सपक्षः नास्ति, अर्थात् दृष्टान्तः नास्ति, विपक्षः नास्ति। इतः पूर्वं निश्चितसाध्याभाववान् विपक्षः, विपक्षः अपि यस्य हेतोः न भवति सः हेतुः असाधारणदोषग्रस्तः। उदाहरणार्थं शब्दः नित्यः शब्दत्वात्। नाम नित्यत्वस्य अत्र सपक्षः, नित्यत्वस्य सपक्षः भवति आकाशः, विपक्षः भवति घटादयः च। उभयत्रापि नित्यत्वं शब्दत्वं नास्ति एव, केवलं शब्दत्वं शब्दे एव अस्ति। तस्मात् कारणात् इदम् असाधारणसव्यभिचारः। अनन्तरम् अनुपसंहारी। अनुपसंहारी इत्युक्ते अन्वयव्यतिरेकदृष्टान्तरहितः अनुपसंहारी इति। अर्थात् यस्य हेतोः अन्वयव्याप्तिः अपि न भवति, व्यतिरेको व्याप्तिरपि न भवति, स च अनुपसंहारी इत्युच्यते। उदाहरणार्थं सर्वम् अनित्यं प्रमेयत्वात् इति। नाम अत्र अनित्यत्वस्य सपक्षं, नाम अत्र अन्वयव्याप्तिदर्शनार्थम् एकम् उदाहरणं वक्तव्यं। परन्तु सर्वम् इति कथनात् सर्वस्यैव पक्षत्वात् तत्र उदाहरणमेव वक्तुं वयं न शक्नुमः। तस्मात् कारणात् इदम् अनुपसंहारी इत्युच्यते इति सव्यभिचारः। अनन्तरं विरुद्धः। विरुद्धः इत्युक्ते साध्याभावव्याप्तः हेतुः विरुद्धः भवति। अर्थात् यः हेतुः वस्तुतः हेतुः किं करोति? साध्यं साधयति। तद् विना, साध्यस्य साधनं विना यः हेतुः साध्याभावं साधयति तदा सः हेतुः विरुद्धः भवति। उदाहरणार्थं शब्दः नित्यः कार्यत्वात् इति हेतुं वयं पश्यामः। कार्यत्वं कुत्र भवति? यत् नित्यः न भवति तस्मिन् पदार्थे। उदाहरणार्थं घटादिषु भवति। एवञ्च नित्यत्वाभावसाधकं भवति कार्यत्वम्। एवञ्च कार्यत्वरूपे हेतुना नित्यत्वं वयं साधयितुं न शक्नुमः। तस्मात् कारणात् साध्याभावव्याप्तः कार्यत्वरूपहेतुः विरुद्धः इति एवं विरुद्धदोषः। अनन्तरं सत्प्रतिपक्षः। सत्प्रतिपक्षो नाम यस्य हेतोः साध्याभावसाधकं हेत्वन्तरं यदि विद्यते तदा सत्प्रतिपक्षः इत्युच्यते। उदाहरणार्थं शब्दः नित्यः श्रावणत्वात् इति वयं वदामश्चेत् तर्हि साध्याभाव इत्युक्ते नित्यत्वाभावसाधकं हेत्वन्तरम् अस्ति कार्यत्वरूपहेतुः। शब्दः अनित्यः कार्यत्वात् इति। अतः इदं श्रावणत्वरूपहेतुः सत्प्रतिपक्षदोषग्रस्तः इति।
अनन्तरम् असिद्धः असिद्धरूपदोषः त्रिविधः अस्ति। एकम् आश्रयासिद्धः, स्वरूपासिद्धः, व्याप्यत्वासिद्धश्चेति। आश्रयासिद्धः नाम यदि पक्षः एव अप्रसिद्धः भवति तदा आश्रयासिद्धः। उदाहरणार्थं गगनारविन्दं सुरभिः अरविन्दत्वात् सरोजारविन्दवतो इति। एवञ्च गगनारविन्दस्यैव अप्रसिद्धत्वात् अरविन्दत्वम् अरविन्दे भवति, परन्तु गगनारविन्दम् एव अप्रसिद्धं, तस्मात् पक्षस्यैव अप्रसिद्धत्वात् आश्रयासिद्धः इति कश्चन दोषः। अनन्तरं स्वरूपासिद्धः। स्वरूपासिद्धः इत्युक्ते हेतोः यत् स्वरूपं विद्यते तत् यदि पक्षे एव न न घटते तदा स्वरूपासिद्धः। उदाहरणार्थं शब्दः गुणः चाक्षुषत्वात् इति यदि वदामः, चाक्षुषत्वं वस्तुतः चक्षुरिन्द्रिये भवति न तु शब्दे, तस्मात् चाक्षुषत्वरूप हेतोः स्वरूपं शब्दे एव असम्भवात् स्वरूपासिद्धः इति कश्चन दोषः। अनन्तरं व्याप्यत्वासिद्धः। व्याप्यत्वासिद्धो नाम सोपाधिकः हेतुः व्याप्यत्वासिद्धः भवति। अर्थात् उपाधिसहितः यः हेतुः सः व्याप्यत्वासिद्धः। उपाधिः नाम साध्योव्यापकत्वे सति साधन अव्यापकत्वम् इति। अर्थात् यः यत् उपाधित्वेन वयं वदामः तत् साध्येन सह भवति, साधनेन सह न भवति, तदेव स एव उपाधिः भवति। उदाहरणार्थं पर्वतः धूमवान् अग्नेः इति यदा वदामः तर्हि पर्वतः पक्षः, धूमः साध्यम्, अग्निः हेतुः। अस्य अनुमानस्य आर्द्र इंधन संयोगः उपाधिः भवति। उदाहरणं यथा अत्र साध्यं धूमः, धूमः यत्र भवति यज्ञशालायां, तत्रैव आर्द्र इंधन संयोगः तत्र भवति। साधनम् अत्र अग्निः, अग्निः कुत्र भवति? अयोगोलके। यथा महानसादिषु वर्तते तथैव अयोगोलके अपि अस्ति। अयोगोलके अग्निः विद्यते परन्तु तत्र आर्द्र इंधन संयोगः नास्ति। तस्मात् कारणात् अस्य अनुमानस्य उपाधिसत्वात् अग्निरूपहेतुः धूमं साधयितुं न शक्नोति इति व्याप्यत्वासिद्धः। अनन्तरं बाधितः इति नाम बाध इति कश्चन दोषः। अर्थात् सा येन हेतुना वयं साध्यं साधयामः तस्य हेतोः वैपरीत्येन, अर्थात् साध्याभावसाधकं यदि हेत्वन्तरं साध्याभावः यदि प्रमाणान्तरेण यदि निश्चितः भवति सः बाधितः। उदाहरणार्थम् अग्निः अनुष्णः पदार्थत्वात् यदि वदामः तदा वाचप्रत्यक्षेण अग्निः उष्णः इति निश्चितम्। एवञ्च वाचप्रत्यक्षेण सिद्धं विषयं तदभावं यदि साधयामः तदा बाधरूपदोषः भवति। एवञ्च एतादृशबाधग्रस्तः यः हेतुः भवति स च हेतुः साध्यं न साधयति इति। एवं रूपेण यः सद्धेतुः भवति इति सद्धेतोः ज्ञानमपेक्षते, यः हेतुः दुष्टहेतुः अस्ति इति दोषज्ञानमपि अपेक्षते। एवञ्च एतादृशसद्धेतु असद्धेतु ज्ञानेन इतरशास्त्रादिषु वयं प्रविशामः तदा एतादृशज्ञानेनैव वयं यः विषयः साधुः अस्ति यः विषयः असाधुः अस्ति इति वयं सम्यक् ज्ञानं प्राप्तुं शक्नुमः। तस्मादेव एतेषां अनुमानस्य प्राधान्यं विद्यते। अनन्तरं तृतीयं प्रमाणं विद्यते उपमानम् इति। उपमानं नाम उपमिति करणम् उपमानम्। उपमितिः नाम संज्ञासंज्ञसम्बन्धज्ञानं, तत् पदपदार्थसम्बन्धज्ञानं भवेत्। तत् घट इति पदेन घटः बोध्यते, पुस्तकम् इति पदेन पुस्तकं बोध्यते इति पदपदार्थसम्बन्धज्ञानम् उपमितिः भवति। तस्य करणं किम् इत्युक्ते सादृश्यज्ञानम्। उदाहरणार्थम् अहम् एकं वदामि। अत्र कश्चन आरण्यकपुरुषः आगत्य ग्रामीणपुरुषं सूचयति, गवयं भवान् जानाति वा इति। ग्रामीणपुरुषः गवयं कदापि न पश्यति। तर्हि गवयः कथं भवति इति यदि पृच्छति
तदा आरण्यकपुरुषः गोसदृशः भवति गवयः इति उक्त्वा सः गच्छति। अनन्तरं यदा ग्रामीणपुरुषः यदा अरण्यं गच्छति तदा गो सदृशम् एकं पिण्डं पश्यति। तद् दृष्ट्वा तस्य झटिति वाक्यार्थस्मरणं भवति। गोसदृशः गवयः भवति इति आरण्यकपुरुषः वाक्यं स्मृत्वा सः किं चिन्तयति, हो गोसदृशः विद्यते इत्यस्मात् कारणात् अयं गवयपदवाच्यः इति उपमितिं प्राप्नोति। अर्थात् सादृश्यज्ञानं प्राप्नोति। सादृश्यज्ञानात् उपमितिं प्राप्नोति। तदेव तस्य कारणं किम् इत्युक्ते सादृश्यज्ञानम् इति एकं प्रमाणान्तरमिति एते वदन्ति। परन्तु बहुजन इतरदार्शनिकाः वेदान्तिनः उपमानं अनुमाने एव अन्तर्भवति इत्यपि ते कथयन्ति। अनन्तरं शब्दः इति अन्यत् चतुर्थं प्रमाणं। शब्दः इत्युक्ते आप्तवाक्यं शब्दः भवति। तर्हि आप्तः कः? यथार्थं वाक्यं यः वदति सः आप्तः भवति। तर्हि वाक्यं नाम किम् इत्युक्ते पदसमूहः। पदं किं? पदं नाम किम् इत्युक्ते शक्तं पदम्। अर्थात् अस्मात् पदात् अयमर्थः बोद्धव्यः इति ईश्वरसङ्केतः यत्र भवति सः तत्पदं भवति। एवञ्च पदानां समूहः वाक्यं भवति। तादृशं वाक्यं यथार्थं भवेत्। यथार्थं वाक्यं यः वदति सः आप्तः भवति। एवञ्च तदेव उच्यते आप्तवाक्यं शब्दः इत्युक्तं। तर्हि वाक्यार्थज्ञाने किं कारणं? कथं भवति वाक्यार्थज्ञानम् अस्माकम् इत्युक्ते तत्र आकाङ्क्षा, योग्यता, सन्निधिः यदि वाक्ये भवन्ति एते त्रयः तदा एव अस्माकं वाक्यार्थज्ञानं भवति। तर्हि आकाङ्क्षा नाम का इत्युक्ते पदस्य पदान्तर अन्वय व्यतिरेक प्रयुक्त अन्वय अननुभावकत्वम् आकाङ्क्षा इति। उदाहरणार्थम् अहं गौः, अश्वः, पुरुषः अस्ति इति अहम् एकं वाक्यं वदामि चेत् भवन्तः अवगन्तुं न शक्नुवन्ति। कुतः इत्युक्ते तत्र पदान्तरयोः कश्चन अन्वयः न विद्यते। यत्र अन्वयः विद्यते तदा यत्र आकाङ्क्षा पदद्वयोः यत्र आकाङ्क्षा विद्यते तदा एव वाक्यार्थज्ञानं भवति। उदाहरणार्थम् अहं गाम् आनय इति यदा वदामि अथवा पुस्तकम् आनय इति यदा वदामि तर्हि अहं पुस्तकम् इति पदकथनेनैव किं कर्तव्यम् इति आकाङ्क्षा भवति। तदा आनय इति पदम् अन्वयति। यदि अहम् आनय इति पदं प्रयोगं करोमि तदा किम् इति जिज्ञासा भवति। तदा पुस्तकमिति पदम् अन्वयति। एवञ्च यत्र पदद्वयोः परस्पर आकाङ्क्षा विद्यते तादृशं वाक्यम् आकाङ्क्षासहितं वाक्यम् एव वाक्यार्थज्ञाने कारणं भवति इति विषयः। अनन्तरं योग्यता। योग्यता नाम अर्थाबाधो योग्यता। अर्थस्य यत्र अबाधः अर्थात् बाधितः न भवेत् स च अर्थः। उदाहरणार्थम् अग्निना सिञ्चति इति यदा वदाम्यहं वस्तुतः सेचनक्रिया कुत्र भवति? अग्नौ एव भवति। न तु सेचनक्रिया वस्तुतः जले एव भवति, न तु अग्नौ। अग्निं सिञ्चयितुं वयं न शक्नुमः। तस्मात् कारणात् अर्थस्य बाधः विद्यते इत्यस्मात् कारणात् अनेन वाक्येन अस्माकं वाक्यार्थज्ञानं न भवति। वाक्यार्थज्ञानं भवति चेदपि तत् प्रमाणं न भवति इत्यर्थः। पुनः सन्निधिः। सन्निधिः नाम पदानाम् अविलम्बेन उच्चारणं सन्निधिः इति। नाम पदानाम् अद्य आगत्य अहं न्याय इत्युक्त्वा श्वः आगत्य दर्शन, परश्वः आगत्य परिचयः इति वदामि चेत् भवन्तः अवगन्तुं न शक्नुवन्ति। यतोहि पदानां विलम्बेन उच्चारणमस्ति। पदानां यत्र अविलम्बेन उच्चारणं भवति तदा वाक्यार्थज्ञानं भवति इति। स एव सन्निधिः इत्युच्यते। एवञ्च आकाङ्क्षा, योग्यता, सन्निधि यत्र भवन्ति, यस्मिन् वाक्ये भवन्ति तेन वाक्येनैव वाक्यार्थज्ञानं भवति। तच्च वाक्यं यथार्थं यदा भवति तदा एव तद्वाक्यं प्रमाणं भवति। एवञ्च तच्च वाक्यं द्विविधमस्ति, लौकिकं वाक्यं पुनः वैदिकं वाक्यम् इति। वैदिकं नाम वेदः, ईश्वरः स्वयं साक्षात् उक्तवान् इत्यस्मात् कारणात् सर्वोऽपि वेदः प्रमाणं भवति।
अनन्तरं लौकिकं वाक्यं तर्हि सर्वमपि लौकिकं वाक्यं प्रमाणं वा इति चेत् न। यत् आप्तवाक्यं भवति तदेव प्रमाणं भवति। तर्हि गुरुवाक्यं यः आप्तः यथार्थवक्ता यः भवति सः आप्तः, तद्वाक्यमेव प्रमाणं भवति। अन्यत् सर्वमपि अप्रमाणम्, उन्मत्तवाक्यम् इत्यादिकं सर्वमपि प्रमाणं भवति। एवञ्च वाक्यार्थज्ञाने किं कारणम् इत्युक्ते शब्दः। शब्देनैव अस्माकं वाक्यार्थज्ञानं भवति। इत्थं शब्दप्रमाणम्। एवं रूपेण आहत्य चत्वारि प्रमाणानि। एवं प्रमेयं तावत् आत्मा शरीर इन्द्रिय अर्थ बुद्धि मनः प्रवृत्ति दोष प्रेत्यभाव फल दुःख अपवर्गास्तु प्रमेयम्। एवं रूपेण प्रमेयानां विषयः अपि तत्र दर्शितः अस्ति। स अस्तु इति एतावदुक्त्वा अहं मम वाग्व्यापारात् विरमामि। धन्यवादाः।